त्रिपादोर्ध्वमुदैः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत शासनानशने अभे तस्मात् विराट जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भो निमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्मः शरद्भविः सप्तास्यासन् परिधयः त्रिसप्त समिधः कृताः देवा यद्यज्ञम् तन्वानाः अबध्यन् पुरुषम् पशुम् तैयज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् वृषभाज्यम् Ah, ja.